अथ चतुःपञ्चाशत्तमोऽध्यायः। कन्याराशेः हस्तनक्षत्रस्य तृतीयचरणम्। शिव उवाच कौशिकी दक्षिणे कूले कारुको वसति प्रिये विष्णुभक्तिरतो नित्यम् कृषिकर्मसु तत्परः धनं तु सञ्चितं देवी कार्पण्यात् पुण्यवर्जितः एकस्मिन् समये रात्रौ क्षेत्रे व्याघ्रेण वै हतः यमदूतैर्महाघोरे रौरवे नरके गतः 6 वर्षसहस्राणि भुक्त्वा नरकयातनाम् ततः कर्मवशात् देवी बिडालत्वं प्रजायते पुनः कुक्कुटयोनिर्वै शृगालत्वं ततोऽभवत् पुनर्मानुषयोनिश्च मध्यदेशे वरानने पुत्रकन्याविहीनश्च हि अर्शरोगेण पीडितः अस्य शान्तिं प्रवक्ष्यामि पूर्वपापविशुद्धये। सूर्यम् आराधये नित्यं व्रतं सूर्यस्य वासरे गायत्रीमूलमन्त्रेण दशायुतजपं ततः प्रयागे नियतस्नानं माघवैशाखकार्तिके भूमिदानं ततो देवी वित्तशाट्यं न कारयेत् गोमिथुनं ततो दानं सर्वालङ्कारभूषितं कूष्माण्डं नारिकेलं च पञ्चरत्नसमन्वितं गङ्गामध्ये प्रदातव्यं तुलसीपत्रसंयुतं माल्यं च कारये देवी स्वर्णदशफलस्य वै विधिपूर्वं विशेषेण विविधं गन्धचर्चितम् आचार्याय ततो दद्यात् सर्वपापं विनाशयेत् पुत्रश्च जायते देवी कन्यका नैव जायते सर्वे रोगाः क्षयं यान्ति वन्ध्यत्वं च प्रणश्यति काकवन्ध्या लभेत् पुत्रं मृतवत्सा च पुत्रिणी अधनो धनमाप्नोति नात्र कार्या विचारणा इति 54तमोऽध्यायः।